श्रीमद्भागवतांतर्गत गजेंद्र कृत भगवान का स्तवन। गजेंद्र मोक्ष। श्री शुक उवाच। एवं व्यवसितो बुद्धया समाधाय मनोरथी जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितम्। गजेंद्र उवाच। ओम नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभि धीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनिदं निजमाययार्पितं कचिद्विभातं क च तत्तिरोहितम् अविद्रदृक् साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमेतेषु कृतसन्नसो लोकेषु पालेषु च सर्वहेतेषु तमस्तासीधः गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिः विचेष्टतो दुरत्यानुक्रमणः स मावतु दिदृक्ष्वो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतं वनं वने भूतात्मभूतः शूरदः स मे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्यसम्भवाय यः स्वमायया तान्यनुकालं रक्षति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये अरूपाय रुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येन विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदष्ट्रे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमो पर्वगाय परायणाय गुणारनिच्छन्न चिदुष्मपाय तक्षोभविस्फुर्जित मानसाय नैष्कर्म्य भावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि मादृक् प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांशेन सर्वतनु ब्रह्मसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्त ग्रहवित्तजनेषु सक्ते दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहं व्ययं करोतु मेदभृतयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशं व्यक्तमाध्यात्मिकयोगगम्यं
अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन फल्गुया च कल्या कृतः यथा चिर्षोऽग्निः सवितुर्गर्भस्थयो निर्यान्ति संन्यान्त्यसकृत्सरोचिष तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमृत्यतिरङ्ग न स्त्री न षण्ढो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेष जिजीविषे नाहमिहामुया किमन्तर्बहिश्च वृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मनजं ब्रह्मा प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलद्विगुणाय प्रपन्नपालाय दुरन्तशक्तये कदीन्द्रियाणामन वाप्यवर्तमने नायं वेद स्वात्मानं यक्षक्त्या हन्द्या हतं तं दुरत्य महात्म्यं भगवन्मितोऽस्म्यहम्। श्रीशुकोवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपनिर्खिलात्मकवात तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः स संस्तुवब्धिः छन्दोमयेन गरुडेन शम्यमान शक्रायुधो अभ्यगं दासु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मति हरिं ख उपात चक्रम् उच्छिप्य साम्बुजकरं गिर्मः कृच्छ्रा नारायण खिल गुरो भगवन् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्रहमासु सरसः कृप्योच्चहार ग्राहाद् विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिर्मुमुक्षुस्त्रियाणाम्। श्रीमद्भागवतांतर्गत गजेंद्र कृत भगवान का स्तवन गजेंद्र मोक्ष। श्री शुक उवाच एवं व्यवसितो बुद्धया समाधाय मनोरधि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितम्। गजेंद्र उवाच ओम नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनिदं निजमाययार्पितं कचिद्विभातं क च तत्तिरोहितम् अविद्रदृक् साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमेतेषु कृतसन्नसो लोकेषु पालेषु च सर्वहेतेषु तमस्तासीधः गहनं गभीरं यस्तस्य पारेभिर्विराजते विभु न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः को हर्ति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्यानुक्रमणः समावतु दिदृक्ष्वो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः
चरन्त्यलोकव्रतं वनं वने भूतात्मभूतः शूरदः स मे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्यसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये अरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येन विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदष्ट्रे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमो पर्वगाय परायणाय गुणारनिच्छन्न चिदुष्मपाय तक्षोभ विस्फुर्जित मानसाय नैष्कर्म्य भावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि मादृक् प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांशेन सर्वतनो ब्रह्मसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्त ग्रहवित्तजनेषु सक्ते दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिषो रात्यपि देहं व्ययं करतु मेदभृतयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशं व्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन फल्गुया च कल्या कृतः यथा चिर्षोऽग्निः सवितुर्गर्भस्थयो निर्यान्ति सन्यान्त्यसकृत्सरोचिष तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमृत्यतिरङ्ग न स्त्री न षण्ढो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेष जिजीविषे नाहमिहामुया किमन्तर्बहिश्चा वृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्ववेदसं विश्वात्मनजं ब्रह्मा प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलद्विगुणाय प्रपन्नपालाय दुरन्तशक्तये कदीन्द्रियाणामन वाप्यवर्तमने नायं वेद स्वात्मानं यक्षक्त्या हन्द्या हतं
तं दुरत्य महात्म्यं भगवन्मितोऽस्म्यहम्। श्रीशुकोवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपनिर्खिलात्मकवात तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सह संस्तुवब्धिः छन्दोमयेन गरुडेन शम्यमान शक्रायुधो अभ्यगं दासु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मति हरिं ख उपात चक्रम् उच्छिप्य साम्बुजकरं गिर्मः कृच्छ्रा नारायण खिल गुरो भगवन् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्रहमासु सरसः कृप्यजहार ग्राहाद् विपाटित मुखादरिणा गजेन्द्रं संपश्यतां हरिर्मुमुक्षुस्त्रियाणाम्। श्रीमद्भागवतांतर्गत गजेंद्र कृत भगवान का स्तवन। गजेंद्र मोक्ष। श्री शुक उवाच एवं व्यवसितो बुद्धया समाधाय मनोरधि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितं। गजेंद्र उवाच ओम नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमाययार्पितं कचिद्विभातं क च तत्तिरोहितम् अविद्रदृक् साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमेतेषु कृतसन्नसो लोकेषु पालेषु च सर्वहेतेषु तमस्तासीधगहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्यानुक्रमणः स मावतु दिदृक्षो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतं वनं वने भूतात्मभूतः शूरदः स मे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्यसम्भवाय यः स्वमायया तान्यनुकालं रक्षति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये अरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येन विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदष्ट्रे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमो पर्वगाय परायणाय गुणारनिच्छन्न चिदुष्मपाय तक्षोभविस्फुर्जित मानसाय नैष्कर्म्य भावेन
विवर्जितागम स्वयं प्रकाशाय नमस्करोमि। मादृक् प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय। स्वांशेन सर्वतनो ब्रह्मसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्त ग्रह वित्तजनेषु सक्ते दुष्प्रापनाय गुणसंग विवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय। यं धर्मकामार्थ विमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिषो रात्यपि देहं व्ययं करोतु मेदभृतयो विमोक्षणम्। एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशं व्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन फल्गुया च कलया कृतः यथा चिर्षोऽग्निः सवितुर्गर्भस्थयो निर्यान्ति संन्यान्त्यसकृत्सरोचिष तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमृत्यतिरङ्ग न स्त्री न षण्ढो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेष जिजीविषे नाहमिहामुया किमन्तर्बहिश्चा वृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मनजं ब्रह्मा प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं। नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलद्विगुणाय प्रपन्नपालाय दुरन्तशक्तये कदीन्द्रियाणामनवाप्यवर्तमने नायं वेद स्वात्मानं यक्षक्त्या हन्द्या हतं तं दुरत्य माहात्म्यं भगवन्मितोऽस्म्यहम्। श्रीशुकोवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपनिर्खिलात्मकवात तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः स संस्तुवब्धिः छन्दोमयेन गरुडेन शम्यमान शक्रायुधो अभ्यगं दासु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मति हरिं ख उपात चक्रम् उच्छिप्य साम्बुजकरं गिर्मः कृच्छ्रा नारायण खिल गुरो भगवन् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्रहमासु सरसः कृप्यजहार ग्राहाद् विपाटित मुखादरिणा गजेन्द्रं सम्पश्यतां हरिर्मुमुक्षुस्त्रियाणाम्। श्रीमद्भागवतांतर्गत गजेंद्र कृत भगवान का स्तवन। गजेंद्र मोक्ष। श्री शुक उवाच एवं व्यवसितो बुद्धया समाधाय मनोरधि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितं। गजेंद्र उवाच ओम नमो भगवते तस्मै यत एतच्चिदात्मकं
पुरुषायादिबीजाय परेशायाभि धीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमाययार्पितं क्वचिद्विभातं क च तत्तिरोहितम् अविद्रदृक् साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमेतेषु कृतसन्नसो लोकेषु पालेषु च सर्वहेतेषु तमस्तासीधः गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम् यथा नटस्याकृतिभिः विचेष्टतो दुरत्यानुक्रमणः स मावतु दिदृक्षो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतं वनं वने भूतात्मभूतः सुहृदः स मे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्यसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये अरूपाय रुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येन विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदष्ट्रे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमो पर्वगाय परायणाय गुणारनिच्छन्न चिदुष्मपाय तक्षोभ विस्फुर्जित मानसाय नैष्कर्म्य भावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि मादृक् प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांशेन सर्वतनो ब्रह्मसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्त ग्रहवित्तजनेषु सक्ते दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहं व्ययं करोतु मेदभृतयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशं व्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन फल्गुया च कलया कृतः यथा चिर्षोऽग्निः सवितुर्गर्भस्थयो निर्यान्ति संन्यान्त्यसकृत्सरोचिष तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः
खानि शरीर सर्गाः स वै न देवासुरमृत्यतिरङ्ग न स्त्री न षण्ढो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेष जिजीविषे नाहमिहामुया किमन्तर्बहिश्च वृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मनजं ब्रह्मा प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलद्विगुणाय प्रपन्नपालाय दुरन्तशक्तये कदीन्द्रियाणामनवाप्यवर्तमने नायं वेद स्वात्मानं यक्षक्त्या हन्द्या हतं तं दुरत्य माहात्म्यं भगवन्मितोऽस्म्यहम्। श्रीशुकोवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपनिर्खिलात्मकवात् तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः स संस्तुवब्धिः छन्दोमयेन गरुडेन शम्यमान शक्रायुधो अभ्यगं दासु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मति हरिं ख उपात चक्रम् उच्छिप्य साम्बुजकरं गिर्मः कृच्छ्रा नारायण खिल गुरो भगवन् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्रहमासु सरसः कृप्यजहार ग्राहाद् विपाटित मुखादरिणा गजेन्द्रं संपश्यतां हरिर्मुमुक्षुस्त्रियाणाम्। श्रीमद्भागवतांतर्गत गजेंद्र कृत भगवान का स्तवन। गजेंद्र मोक्ष। श्री शुक उवाच एवं व्यवसितो बुद्धया समाधाय मनोरधि जजाप परमं जाप्यं प्राक्जन्मन्युशिक्षितं। गजेंद्र उवाच ओम नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनिदं निजमाययार्पितं कचिद्विभातं क च तत्तिरोहितम् अविद्रदृक् साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमेतेषु कृतसन्नसो लोकेषु पालेषु च सर्वहेतेषु तमस्तासीधः गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिः विचेष्टतो दुरत्यानुक्रमणः समावतु दिदृक्षो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतं वनं वने भूतात्मभूतः शूरदः स मे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्यसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये
अरूपाय रुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येन विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदष्ट्रे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमो पर्वगाय परायणाय गुणारनिच्छन्न चिदुष्मपाय तक्षोभ विस्फुर्जित मानसाय नैष्कर्म्य भावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि मादृक् प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांशेन सर्वतनो ब्रह्मसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्त ग्रहवित्तजनेषु सक्ते दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहं व्ययं करोतु मेदभृतयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशं व्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन फल्गुया च कलया कृतः यथा चिर्षोऽग्निः सवितुर्गर्भस्थयो निर्यान्ति संन्यान्त्यसकृत्सरोचिष तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमृत्यतिरङ्ग न स्त्री न षण्ढो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेष जिजीविषे नाहमिहामुया किमन्तर्बहिश्चा वृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मनजं ब्रह्मा प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलद्विगुणाय प्रपन्नपालाय दुरन्तशक्तये कदीन्द्रियाणामनवाप्यवर्तमने नायं वेद स्वात्मानं यक्षक्त्या हन्द्या हतं तं दुरत्य माहात्म्यं भगवन्मितोऽस्म्यहम् श्रीशुकोवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपनिर्खिलात्मकवात तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः
स्तोत्रं निशम्य दिविजयः स संस्तुवब्धिः छन्दोमयेन गरुडेन शम्यमान शक्रायुधो अभ्यगं दासु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मति हरिं ख उपात चक्रम् उच्छिप्य साम्बुजकरं गिर्मः कृच्छ्रा नारायण खिल गुरो भगवन् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्रहमासु सरसः कृप्योज्जहार ग्राहाद् विपाटित मुखादरिणा गजेन्द्रं संपशितां हरिर्मुमुषुस्त्रियाणाम्। श्रीमद्भागवतांतर्गत गजेंद्र कृत भगवान का स्तवन। गजेंद्र मोक्ष। श्री शुक उवाच एवं व्यवसितो बुद्धया समाधाय मनोरधि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितम्। गजेंद्र उवाच ओम नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमाययार्पितं कचिद्विभातं क च तत्तिरोहितम् अविद्रदृक् साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमेतेषु कृतसन्नसो लोकेषु पालेषु च सर्वहेतेषु तमस्तासीधः गहनं गभीरं यस्तस्य पारेऽभिविराजते विभु न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिः विचेष्टतो दुरत्यानुक्रमणः स मावतु दिदृक्ष्वो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतं वनं वने भूतात्मभूतः शूरदः स मे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्यसम्भवाय यः स्वमायया तान्यनुकालं रक्षति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये अरूपाय रुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येन विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदष्ट्रे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमो पर्वगाय परायणाय गुणारनिच्छन्न चिदुष्मपाय तक्षोभ विस्फुर्जित मानसाय नैष्कर्म्य भावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि मादृक् प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांशेन सर्वतनु ब्रह्मसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्त ग्रहवित्तजनेषु सक्ते दुष्प्रापणाय गुणसङ्गविवर्जिताय
मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय। यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिषो रात्यपि देहं व्ययं करोतु मेदभृतयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशं व्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन फल्गुया च कल्या कृतः यथा चिर्षोऽग्निः सवितुर्गर्भस्थयो निर्यान्ति संन्यान्त्यसकृत्सरोचिष तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमृत्यतिरङ्ग न स्त्री न षण्ढो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेष जिजीविषे नाहमिहामुया किमन्तर्बहिश्चा वृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मनजं ब्रह्मा प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलद्विगुणाय प्रपन्नपालाय दुरन्तशक्तये कदीन्द्रियाणामन वाप्यवर्तमने नायं वेद स्वात्मानं यक्षक्त्या हन्द्या हतं तं दुरत्य महात्म्यं भगवन्मितोऽस्म्यहम्। श्रीशुकोवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपनिर्खिलात्मकवात तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सहसंस्तुवब्धिः छन्दोमयेन गरुडेन शम्यमान शक्रायुधो अभ्यगं दासु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मति हरिं ख उपातचक्रम् उच्छिप्य साम्बुजकरं गिर्मः कृच्छ्रा नारायण खिल गुरो भगवन् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्रहमासु सरसः कृप्योच्चहार ग्राहाद् विपाटित मुखादरिणा गजेन्द्रं सम्पश्यतां हरिर्मुमुक्षुस्त्रियाणाम्। श्रीमद्भागवतांतर्गत गजेंद्र कृत भगवान का स्तवन। गजेंद्र मोक्ष। श्री शुक उवाच एवं व्यवसितो बुद्धया समाधाय मनोरधि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितं। गजेंद्र उवाच ओम नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनिदं निजमाययार्पितं कचिद्विभातं क च तत्तिरोहितम् अविद्रदृक् साक्षुभयं तदीक्षते
स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमेतेषु कृतसन्नसो लोकेषु पालेषु च सर्वहेतेषु तमस्तासीधः गहनं गभीरं यस्तस्य पारेभिर्विराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम् यथा नटस्याकृतिभिर्विचेष्टतो दुरत्यानुक्रमणः समावतु दिदृक्षो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतं वनं वने भूतात्मभूतः शूरदः स मे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्यसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये अरूपाय रुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येन विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदष्ट्रे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमो पर्वगाय परायणाय गुणारनिच्छन्न चिदुष्मपाय तक्षोभविस्फुर्जित मानसाय नैष्कर्म्य भावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि मादृक् प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांशेन सर्वतनो ब्रह्मसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्त ग्रहवित्तजनेषु सक्ते दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिषो रात्यपि देहं व्ययं करोतु मेदभृतयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशं व्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन फल्गुया च कल्या कृतः यथा चिर्षोऽग्निः सवितुर्गर्भस्थयो निर्यान्ति संन्यान्त्यसकृत्सरोचिष तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमृत्यतिरङ्ग न स्त्री न षण्ढो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेष जिजीविषे नाहमिहामुया किमन्तर्बहिश्च वृतये भयोन्या इच्छामि कालेन न यस्य विप्लव
तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मनजं ब्रह्मा प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलद्विगुणाय प्रपन्नपालाय दुरन्तशक्तये कदीन्द्रियाणामनवाप्यवर्तमने नायं वेद स्वात्मानं यक्षक्त्या हन्द्या हतं तं दुरत्य महात्म्यं भगवन्मितोऽस्म्यहम्। श्रीशुकोवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपनिर्खिलात्मकवात तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सह संस्तुवब्धिः छन्दोमयेन गरुडेन शम्यमान शक्रायुधो अभ्यगं दासु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मति हरिं ख उपात चक्रम् उच्छिप्य साम्बुजकरं गिर्मः कृच्छ्रा नारायण खिल गुरो भगवन् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमासु सरसः कृप्यजहार ग्राहाद् विपाटित मुखादरिणा गजेन्द्रं संपश्यतां हरिर्मुमुक्षुस्त्रियाणाम्। श्रीमद्भागवतांतर्गत गजेंद्र कृत भगवान का स्तवन। गजेंद्र मोक्ष। श्री शुक उवाच एवं व्यवसितो बुद्धया समाधाय मनोरधि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितं। गजेंद्र उवाच ओम नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमाययार्पितं कचिद्विभातं क च तत्तिरोहितम् अविद्रदृक् साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमेतेषु कृतसन्नसो लोकेषु पालेषु च सर्वहेतेषु तमस्तासीधः गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम् यथा नटस्याकृतिभिर्विचेष्टतो दुरत्यानुक्रमणः स मावतु दिदृक्षो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतं वनं वने भूतात्मभूतः शूरदः स मे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्यसम्भवाय यः स्वमायया तान्यनुकालं रक्षति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये अरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येन विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे
निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणदष्ट्रे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमो पर्वगाय परायणाय गुणारनिच्छन्न चिदुष्मपाय तक्षोभ विस्फुर्जित मानसाय नैष्कर्म्य भावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि। मादृक् प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांशेन सर्वतनो ब्रह्मसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्त ग्रह वित्तजनेषु सक्ते दुष्प्रापणाय गुणसंग विवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय। यं धर्मकामार्थ विमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहं व्ययं करोतु मेदभृतयो विमोक्षणम्। एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशं व्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन फल्गुया च कलया कृतः यथा चिर्षोऽग्निः सवितुर्गर्भस्थयो निर्यान्ति संन्यान्त्यसकृत्सरोचिष तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमृत्यतिरङ्ग न स्त्री न षण्ढो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेष जिजीविषे नाहमिहामुया किमन्तर्बहिश्च वृतये भयोन्या इच्छामि कालेन न यस्य विप्लव स्तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मनजं ब्रह्मा प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम्। नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलद्विगुणाय प्रपन्नपालाय दुरन्तशक्तये कदीन्द्रियाणामन वाप्यवर्तमने नायं वेद स्वात्मानं यक्षक्त्या हन्द्या हतं तं दुरत्य महात्म्यं भगवन्मितोऽस्म्यहम्। श्रीशुकोवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपनिर्खिलात्मकवात तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः स संस्तुवब्धिः छन्दोमयेन गरुडेन शम्यमान शक्रायुधो अभ्यगं दासु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मति हरिं ख उपात चक्रम् उच्छिप्य साम्बुजकरं गिर्मः कृच्छ्रा
नारायण खिल गुरो भगवन् नमस्ते। तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमासु सरसः कृप्यजहार। ग्राहाद् विपाटित मुखादरिणा गजेन्द्रं संपश्यतां हरिर्मुमुक्षुस्त्रियाणाम्। श्रीमद्भागवतांतर्गत गजेंद्र कृत भगवान का स्तवन। गजेंद्र मोक्ष। श्री शुक उवाच एवं व्यवसितो बुद्धया समाधाय मनोरथी जजाप परमं जाप्यं प्राक्जन्मन्युशिक्षितम्। गजेंद्र उवाच ओम नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभि धीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनिदं निजमाययार्पितं क्वचिद् विभातं क च तत्तिरोहितम् अविद्रदृक् साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चत्वमेतेषु कृतसन्नसो लोकेषु पालेषु च सर्वहेतेषु तमस्तासीधः गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः। न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम्। यथा नटस्याकृतिभिः विचेष्टतो दुरत्यानुक्रमणः स मावतु। दिदृक्षो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतं वनं वने भूतात्मभूतः शूरदः स मे गतिः। न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा। तथापि लोकाप्यसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये अरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येन विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणदष्ट्रे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमो पर्वगाय परायणाय गुणारनिच्छन्न चिदुष्मपाय तक्षोभ विस्फुर्जित मानसाय नैष्कर्म्य भावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि। मादृक् प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांशेन सर्वतनु ब्रह्मसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्त ग्रहवित्तजनेषु सक्ते दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय। यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहं व्ययं करोतु मेदभृतयो विमोक्षणम्।
एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशं व्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन फल्गुया च कलया कृतः यथा चिर्षोऽग्निः सवितुर्गर्भस्थयो निर्यान्ति सन्यान्त्यसकृत्सरोचिष तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमृत्यतिरङ्ग न स्त्री न षण्ढो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेष जिजीविषे नाहमिहामुया किमन्तर्बहिश्च वृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलद्विगुणाय प्रपन्नपालाय दुरन्तशक्तये कदीन्द्रियाणामनवाप्यवर्तमने नायं वेद स्वात्मानं यक्षक्त्या हन्द्या हतं तं दुरत्य माहात्म्यं भगवन्मितोऽस्म्यहम्। श्रीशुकोवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपनिर्खिलात्मकवात तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः स संस्तुवब्धिः छन्दोमयेन गरुडेन शम्यमान शक्रायुधो अभ्यगं दासु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मति हरिं ख उपात चक्रम् उच्छिप्य साम्बुजकरं गिर्मः कृच्छ्रा नारायण खिल गुरो भगवन् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमासु सरसः कृप्यजहार ग्राहाद् विपाटित मुखादरिणा गजेन्द्रं संपश्यतां हरिर्मुमुक्षुस्त्रियाणाम्। श्रीमद्भागवतांतर्गत गजेंद्र कृत भगवान का स्तवन। गजेंद्र मोक्ष। श्री शुक उवाच एवं व्यवसितो बुद्धया समाधाय मनोरधि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितं। गजेंद्र उवाच ओम नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनिदं निजमाययार्पितं कचिद्विभातं क च तत्तिरोहितम् अविद्रदृक् साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चत्वमेतेषु कृतसन्नसो लोकेषु पालेषु च सर्वहेतेषु तमस्तासीधगहनं गभीरं यस्तस्य पारेभिर्विराजते विभु।
न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः को हर्ति गन्तुमीरितुम् यथा नटस्याकृतिभिः विचेष्टतो दुरत्यानुक्रमणः समावतु दिदृक्ष्वो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतं वनं वने भूतात्मभूतः शूरदः स मे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्यसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये अरूपाय रुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येन विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदष्ट्रे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमो पर्वगाय परायणाय गुणारनिच्छन्न चिदुष्मपाय तक्षोभ विस्फुर्जित मानसाय नैष्कर्म्य भावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि मादृक् प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांशेन सर्वतनो ब्रह्मसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्त ग्रहवित्तजनेषु सक्ते दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहं व्ययं करोतु मेदभृतयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशं व्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन फल्गुया च कल्या कृतः यथा चिर्षोऽग्निः सवितुर्गर्भस्थयो निर्यान्ति संन्यान्त्यसकृत्सरोचिष तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमृत्यतिरङ्ग न स्त्री न षण्ढो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेष झिझिविषे नाहमिहामुया किमन्तर्बहिश्चा वृतये भयोन्या इच्छामि कालेन न यस्य विप्लव स्तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मनजं ब्रह्मा प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं
प्रपश्यन्ति योगेशं तं नतो अस्म्यहम्। नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलद्विगुणाय प्रपन्नपालाय दुरन्तशक्तये कदीन्द्रियाणामन वाप्यवर्तमने नायं वेद स्वात्मानं यक्षक्त्या हन्द्या हतं तं दुरत्य महात्म्यं भगवन्मितो अस्म्यहम्। श्रीशुकोवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपनिर्खिलात्मकवात तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सहसंस्तुवब्धिः छन्दोमयेन गरुडेन शम्यमान शक्रायुधो अभ्यगं दासु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मति हरिं ख उपात चक्रम् उच्छिप्य साम्बुजकरं गिर्मः कृच्छ्रा नारायण खिल गुरो भगवन् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्रहमासु सरसः कृप्योच्चहार ग्राहाद् विपाटित मुखादरिणा गजेन्द्रं संपश्यतां हरिर्मुमुक्षुस्त्रियाणाम्। श्रीमद् भागवतांतर्गत गजेंद्र कृत भगवान का स्तवन। गजेंद्र मोक्ष। श्री शुक उवाच एवं व्यवसितो बुद्धया समाधाय मनोरधि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितम्। गजेंद्र उवाच ओम नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनिदं निजमाययार्पितं कचिद्विभातं क च तत्तिरोहितम् अविद्रदृक् साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमेतेषु कृतसन्नसो लोकेषु पालेषु च सर्वहेतेषु तमस्तासीधः गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः को हर्ति गन्तुमीरितुं यथा नटस्याकृतिभिः विचेष्टतो दुरत्यानुक्रमणः स मावतु दिदृक्ष्वो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतं वनं वने भूतात्मभूतः शूरदः स मे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्यसम्भवाय यः स्वमायया तान्यनुकालं रक्षति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये अरूपाय रुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येन विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदष्ट्रे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः
नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमो पर्वगाय परायणाय गुणारनिच्छन्न चिदुष्मपाय तक्षोभ विस्फुर्जित मानसाय नैष्कर्म्य भावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि मादृक् प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांशेन सर्वतनो ब्रह्मसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्त ग्रह वित्त जनेषु सक्ते दुष्प्रापनाय गुणसंग विवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थ विमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिषो रात्यपि देहं व्ययं करतु मेदभृतयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशं व्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन फल्गुया च कल्या कृतः यथा चिर्षोऽग्निः सवितुर्गर्भस्थयो निर्यान्ति सन्यान्त्यसकृत्सरोचिष तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमृत्यतिरङ्ग न स्त्री न षण्ढो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेष जिजीविषे नाहमिहामुया किमन्तर्बहिश्चा वृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मनजं ब्रह्मा प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलद्विगुणाय प्रपन्नपालाय दुरन्तशक्तये कदीन्द्रियाणामन वाप्यवर्तमने नायं वेद स्वात्मानं यक्षक्त्या हन्द्या हतं तं दुरत्य महात्म्यं भगवन्मितोऽस्म्यहम् श्रीशुकोवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपनिर्खिलात्मकवात तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सहसंस्तुवब्धिः छन्दोमयेन गरुडेन शम्यमान शक्रायुधो अभ्यगं दासु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मति हरिं ख उपातचक्रम् उच्छिप्य साम्बुजकरं गिर्मः कृच्छ्रा नारायण खिल गुरो भगवन् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमासु सरसः कृप्योच्चहार ग्राहाद् विपाटित मुखादरिणा गजेन्द्रं सम्पश्यतां हरिर्मुमुष दुस्त्रियाणाम्